श्रीविष्णुपञ्जरस्तोत्रम् पुलस्त्य उवाच। एतानि ते मयोक्तानि व्रतान्युक्तानि कामिभिः प्रवक्ष्याम्यधुना त्वेतद्वैष्णवं पञ्जरं शुभम्। नमो नमस्ते गोविन्द चक्रं गृह्य सुदर्शकम्। प्राच्यां रक्षस्व मां विष्णो त्वामहं शरणं गतः। गदां कौमोदकीं गृह्य पद्मनाभामि तद्युते। यां यां रक्षस्व मां विष्णो त्वामहं शरणं गतः। हलमादाय सौनन्दं नमस्ते पुरुषोत्तम। प्रतीच्यां रक्ष मे विष्णो भवन्तं शरणं गतः। मुसलं शातनं गृह्य पुण्डरीकाक्ष रक्ष माम्। उत्तरस्यां जगन्नाथ भवन्तं शरणं गतः। शारङ्गमादाय च धनुरस्त्रं नारायणं हरे। नमस्ते रक्ष रक्षोघ्न ऐशान्यां शरणं गतः। पाञ्चजन्यं महाशङ्ख मन्त्रबोध्यं च पङ्कजं। प्रगृह्य रक्ष मां विष्णो आग्नेय्यां यज्ञसूकरम्। चरमसूर्यशतं गृह्य खड्गं चन्द्रमसं तथा। नैऋत्यां मां च रक्षस्व दिव्यमूर्तेन्द्रकेसरीन्। वैजयन्तीं प्रगृह्य त्वं श्रीवत्सं कण्ठभूषणम्। वायव्यां रक्ष मां देव अश्वशीर्ष नमोऽस्तु ते। वैनतेयं समारुह्य अन्तरिक्षे जनार्दन। मां त्वं रक्षाजित सदा नमस्ते त्वपराजित। विशालाक्षं समारुह्य रक्ष मां त्वं रसातले। अकूपार नमस्तुभ्यं महामोह नमोऽस्तु ते। करशीर्षाङ्ग सर्वेषु तथाष्टबाहुपञ्जरम्। कृत्वा रक्षस्व मां देव नमस्ते पुरुषोत्तम। एतदुक्तं भगवता वैष्णवं पञ्जरं महत्। पुरा रक्षार्थमीशेन कात्यायन्ये द्विजोत्तम। नाशयामास सा यत्र दानवं महिषासुरम्। नमरं रक्तबीजं च यथान्यान् सुरकण्टकान्। एतानि ते मयोक्तानि व्रतान्युक्तानि कामिभिः प्रवक्ष्याम्यधुना त्वेतद्वैष्णवं पञ्जरं शुभम्। नमो नमस्ते गोविन्द चक्रं गृह्य सुदर्शकम्। प्राच्यां रक्षस्व मां विष्णो त्वामहं शरणं गतः। गदां कौमोदकीं गृह्य पद्मनाभामि तद्युते। यां यां रक्षस्व मां विष्णो त्वामहं शरणं गतः। हलमादाय सौनन्दं नमस्ते पुरुषोत्तम। प्रतीच्यां रक्ष मे विष्णो भवन्तं शरणं गतः। मुसलं शातनं गृह्य पुण्डरीकाक्ष रक्ष माम्। उत्तरस्यां जगन्नाथ भवन्तं शरणं गतः। शारङ्गमादाय च धनुरस्त्रं नारायणं हरे। नमस्ते रक्ष रक्षोघ्न ऐशान्यां शरणं गतः। पाञ्चजन्यं महाशङ्ख मन्त्रबोध्यं च पङ्कजं। प्रगृह्य रक्ष मां विष्णो आग्नेय्यां यज्ञसूकरम्। चरमसूर्यशतं गृह्य खड्गं चन्द्रमसं तथा। नैऋत्यां मां च रक्षस्व दिव्यमूर्तेन्द्रकेसरीन्। वैजयन्तीं प्रगृह्य त्वं श्रीवत्सं कण्ठभूषणम्। वायव्यां रक्ष मां देव अश्वशीर्ष नमोऽस्तु ते। वैनतेयं समारुह्य अन्तरिक्षे जनार्दन। मां त्वं रक्षाजित सदा नमस्ते त्वपराजित। विशालाक्षं समारुह्य रक्ष मां त्वं रसातले। अकूपार नमस्तुभ्यं महामोह नमोऽस्तु ते। करशीर्षाङ्ग सर्वेषु तथाष्टबाहुपञ्जरम्। कृत्वा रक्षस्व मां देव नमस्ते पुरुषोत्तम। एतदुक्तं भगवता वैष्णवं पञ्जरं महत्। पुरा रक्षार्थमीशेन कात्यायन्ये द्विजोत्तम। नाशयामास सा यत्र दानवं महिषासुरम्। नमरं रक्तबीजं च यथान्यान् सुरकण्टकान्। एतानि ते मयोक्तानि व्रतान्युक्तानि कामिभिः प्रवक्ष्याम्यधुना त्वेतद्वैष्णवं पञ्जरं शुभम्।
नमो नमस्ते गोविन्द चक्रं गृह्य सुदर्शकम् प्राच्यां रक्षस्व मां विष्णो त्वामहं शरणं गतः गदां कौमोदकीं गृह्य पद्मनाभामि तद्युते यां यां रक्षस्व मां विष्णो त्वामहं शरणं गतः हलमादाय सौनन्दं नमस्ते पुरुषोत्तम प्रतीच्यां रक्ष मे विष्णो भवन्तं शरणं गतः मुसलं शातनं गृह्य पुण्डरीकाक्ष रक्ष माम् उत्तरस्यां जगन्नाथ भवन्तं शरणं गतः शारङ्गमादाय च धनुरस्त्रं नारायणं हरे नमस्ते रक्ष रक्षोघ्न ऐशान्यां शरणं गतः पाञ्चजन्यं महाशङ्ख मन्त्रबोध्यं च पङ्कजं प्रगृह्य रक्ष मां विष्णो आग्नेय्यां यज्ञसूकरं चरमसूर्यशतं गृह्य खड्गं चन्द्रमसं तथा नैऋत्यां मां च रक्षस्व दिव्यमूर्तेन्द्रकेसरीन् वैजयन्तीं प्रगृह्य त्वं श्रीवत्सं कण्ठभूषणं वायव्यां रक्ष मां देव अश्वत्शीर्ष नमोऽस्तु ते वैनतेयं समारुह्य अन्तरिक्षे जनार्दन मां त्वं रक्षाजित सदा नमस्ते त्वपराजित विशालाक्षं समारुह्य रक्ष मां त्वं रसातले अकूपार नमस्तुभ्यं महामोह नमोऽस्तु ते कर्षेशाङ्ग सर्वेषु तथाष्टबाहुपञ्जरं कृत्वा रक्षस्व मां देव नमस्ते पुरुषोत्तम एतदुक्तं भगवता वैष्णवं पञ्जरं महत् पुरा रक्षार्थमीशेन कात्यायन्ये द्विजोत्तमा नाशयामास सा यत्र दानवं महिषासुरं नमरं रक्तबीजं च यथान्यान् सुरकण्टकान् एतानि ते मयोक्तानि व्रतान्युक्तानि कामिभिः प्रवक्ष्याम्यधुना त्वेतद्वैष्णवं पञ्जरं शुभं नमो नमस्ते गोविन्द चक्रं गृह्य सुदर्शकम् प्राच्यां रक्षस्व मां विष्णो त्वामहं शरणं गतः गदां कौमोदकीं गृह्य पद्मनाभामि तद्युते यां यां रक्षस्व मां विष्णो त्वामहं शरणं गतः हलमादाय सौनन्दं नमस्ते पुरुषोत्तम प्रतीच्यां रक्ष मे विष्णो भवन्तं शरणं गतः मुसलं शातनं गृह्य पुण्डरीकाक्ष रक्ष माम् उत्तरस्यां जगन्नाथ भवन्तं शरणं गतः शारङ्गमादाय च धनुरस्त्रं नारायणं हरे नमस्ते रक्ष रक्षोघ्न ऐशान्यां शरणं गतः पाञ्चजन्यं महाशङ्ख मन्त्रबोध्यं च पङ्कजं प्रगृह्य रक्ष मां विष्णो आग्नेय्यां यज्ञसूकरं चरमसूर्यशतं गृह्य खड्गं चन्द्रमसं तथा नैऋत्यां मां च रक्षस्व दिव्यमूर्तेन्द्रकेसरीन् वैजयन्तीं प्रगृह्य त्वं श्रीवत्सं कण्ठभूषणं वायव्यां रक्ष मां देव अश्वत्शीर्ष नमोऽस्तु ते वैनतेयं समारुह्य अन्तरिक्षे जनार्दन मां त्वं रक्षाजित सदा नमस्ते त्वपराजित विशालाक्षं समारुह्य रक्ष मां त्वं रसातले अकूपार नमस्तुभ्यं महामोह नमोऽस्तु ते कर्षेशाङ्ग सर्वेषु तथाष्टबाहुपञ्जरं कृत्वा रक्षस्व मां देव नमस्ते पुरुषोत्तम एतदुक्तं भगवता वैष्णवं पञ्जरं महत् पुरा रक्षार्थमीशेन कात्यायन्ये द्विजोत्तमा नाशयामास सा यत्र दानवं महिषासुरं नमरं रक्तबीजं च यथान्यान् सुरकण्टकान् एतानि ते मयोक्तानि व्रतान्युक्तानि कामिभिः प्रवक्ष्याम्यधुना त्वेतद्वैष्णवं पञ्जरं शुभं नमो नमस्ते गोविन्द चक्रं गृह्य सुदर्शकम् प्राच्यां रक्षस्व मां विष्णो त्वामहं शरणं गतः गदां कौमोदकीं गृह्य पद्मनाभामि तद्युते यां यां रक्षस्व मां विष्णो त्वामहं शरणं गतः
हलमादाय सौनन्दं नमस्ते पुरुषोत्तम प्रतीच्यां रक्ष मे विष्णो भवन्तं शरणं गतः मुसलं शातनं गृह्य पुण्डरीकाक्ष रक्ष माम् उत्तरस्यां जगन्नाथ भवन्तं शरणं गतः शारङ्गमादाय च धनुरस्त्रं नारायणं हरे नमस्ते रक्ष रक्षोघ्न ऐशान्यां शरणं गतः पाञ्चजन्यं महाशङ्ख मन्त्रबोध्यं च पङ्कजं प्रगृह्य रक्ष मां विष्णो आग्नेय्यां यज्ञसूकरं चरमसूर्यशतं गृह्य खड्गं चन्द्रमसं तथा नैऋत्यां मां च रक्षस्व दिव्यमूर्तेन्द्रकेसरीन् वैजयन्तीं प्रगृह्य त्वं श्रीवत्सं कण्ठभूषणं वायव्यां रक्ष मां देव अश्वत्शीर्ष नमोऽस्तु ते वैनतेयं समारुह्य अन्तरिक्षे जनार्दन मां त्वं रक्षाजित सदा नमस्ते त्वपराजित विशालाक्षं समारुह्य रक्ष मां त्वं रसातले अकूपार नमस्तुभ्यं महामोह नमोऽस्तु ते कर्षेशाङ्ग सर्वेषु तथाष्टबाहुपञ्जरं कृत्वा रक्षस्व मां देव नमस्ते पुरुषोत्तम एतदुक्तं भगवता वैष्णवं पञ्जरं महत् पुरा रक्षार्थमीशेन कात्यायन्ये द्विजोत्तमा नाशयामास सा यत्र दानवं महिषासुरं नमरं रक्तबीजं च यथान्यान् सुरकण्टकान् एतानि ते मयोक्तानि व्रतान्युक्तानि कामिभिः प्रवक्ष्याम्यधुना त्वेतद्वैष्णवं पञ्जरं शुभं नमो नमस्ते गोविन्द चक्रं गृह्य सुदर्शकं प्राच्यां रक्षस्व मां विष्णो त्वामहं शरणं गतः गदां कौमोदकीं गृह्य पद्मनाभामितद्युते यां रक्षस्व मां विष्णो त्वामहं शरणं गतः हलमादाय सौनन्दं नमस्ते पुरुषोत्तम प्रतीच्यां रक्ष मे विष्णो भवन्तं शरणं गतः मुसलं शातनं गृह्य पुण्डरीकाक्ष रक्ष माम् उत्तरस्यां जगन्नाथ भवन्तं शरणं गतः शारङ्गमादाय च धनुरस्त्रं नारायणं हरे नमस्ते रक्ष रक्षोघ्न ऐशान्यां शरणं गतः पाञ्चजन्यं महाशङ्ख मन्त्रबोध्यं च पङ्कजं प्रगृह्य रक्ष मां विष्णो आग्नेय्यां यज्ञसूकरं चरमसूर्यशतं गृह्य खड्गं चन्द्रमसं तथा नैऋत्यां मां च रक्षस्व दिव्यमूर्तेन्द्रकेसरीन् वैजयन्तीं प्रगृह्य त्वं श्रीवत्सं कण्ठभूषणं वायव्यां रक्ष मां देव अश्वत्शीर्ष नमोऽस्तु ते वैनतेयं समारुह्य अन्तरिक्षे जनार्दन मां त्वं रक्षाजित सदा नमस्ते त्वपराजित विशालाक्षं समारुह्य रक्ष मां त्वं रसातले अकूपार नमस्तुभ्यं महामोह नमोऽस्तु ते कर्षेशाङ्ग सर्वेषु तथाष्टबाहुपञ्जरं कृत्वा रक्षस्व मां देव नमस्ते पुरुषोत्तम एतदुक्तं भगवता वैष्णवं पञ्जरं महत् पुरा रक्षार्थमीशेन कात्यायन्ये द्विजोत्तमा नाशयामास सा यत्र दानवं महिषासुरं नमरं रक्तबीजं च यथान्यान् सुरकण्टकान् एतानि ते मयोक्तानि व्रतान्युक्तानि कामिभिः प्रवक्ष्याम्यधुना त्वेतद्वैष्णवं पञ्जरं शुभं नमो नमस्ते गोविन्द चक्रं गृह्य सुदर्शकं प्राच्यां रक्षस्व मां विष्णो त्वामहं शरणं गतः गदां कौमोदकीं गृह्य पद्मनाभामितद्युते यां रक्षस्व मां विष्णो त्वामहं शरणं गतः हलमादाय सौनन्दं नमस्ते पुरुषोत्तम प्रतीच्यां रक्ष मे विष्णो भवन्तं शरणं गतः मुसलं शातनं गृह्य पुण्डरीकाक्ष रक्ष माम् उत्तरस्यां जगन्नाथ भवन्तं शरणं गतः
शारङ्गमादाय च धनुरस्त्रं नारायणं हरे। नमस्ते रक्ष रक्षोघ्न एषान्यां शरणं गतः। पाञ्चजन्यं महाशङ्ख मन्त्रबोध्यं च पङ्कजं प्रगृह्य रक्ष्य मां विष्णो आग्नेय्यां यज्ञसूकरम्। चरमसूर्यशतं गृह्य खड्गं चन्द्रमसं तथा नैऋत्यां मां च रक्षस्व दिव्यमूर्ते नृकेसरीन्। वैजयन्तीं प्रगृह्य त्वं श्रीवत्सं कण्ठभूषणम्। वायव्यां रक्ष्य मां देव अश्वशीर्ष नमोऽस्तु ते। वैनतेयं समारुह्य अन्तरिक्षे जनार्दन मां त्वं रक्षाजित सदा नमस्ते त्वपराजित। विशालाक्षं समारुह्य रक्ष्य मां त्वं रसातले। अकूपार नमस्तुभ्यं महामोह नमोऽस्तु ते। कर्षेशाङ्ग सर्वेषु तथाष्टबाहुपञ्जरम् कृत्वा रक्षस्व मां देव नमस्ते पुरुषोत्तम। एतदुक्तं भगवता वैष्णवं पञ्जरं महत् पुरा रक्षार्थमीशेन कात्यायन्ये द्विजोत्तम। नाशयामास सा यत्र दानवं महिषासुरम् नमरं रक्तबीजं च यथान्यान् सुरकण्टकान्। एतानि ते मयोक्तानि व्रतान्युक्तानि कामिभिः प्रवक्ष्याम्यधुना त्वेतद्वैष्णवं पञ्जरं शुभम्। नमो नमस्ते गोविन्द चक्रं गृह्य सुदर्शकम्। प्राच्यां रक्षस्व मां विष्णो त्वामहं शरणं गतः। गदां कौमोदकीं गृह्य पद्मनाभामि तद्युते यां रक्षस्व मां विष्णो त्वामहं शरणं गतः। हलमादाय सौनन्दं नमस्ते पुरुषोत्तम। प्रतीच्यां रक्ष मे विष्णो भवन्तं शरणं गतः। मुसलं शातनं गृह्य पुण्डरीकाक्ष रक्ष्य माम्। उत्तरस्यां जगन्नाथ भवन्तं शरणं गतः। शारङ्गमादाय च धनुरस्त्रं नारायणं हरे। नमस्ते रक्ष रक्षोघ्न एषान्यां शरणं गतः। पाञ्चजन्यं महाशङ्ख मन्त्रबोध्यं च पङ्कजं प्रगृह्य रक्ष्य मां विष्णो आग्नेय्यां यज्ञसूकरम्। चरमसूर्यशतं गृह्य खड्गं चन्द्रमसं तथा नैऋत्यां मां च रक्षस्व दिव्यमूर्ते नृकेसरीन्। वैजयन्तीं प्रगृह्य त्वं श्रीवत्सं कण्ठभूषणम्। वायव्यां रक्ष्य मां देव अश्वशीर्ष नमोऽस्तु ते। वैनतेयं समारुह्य अन्तरिक्षे जनार्दन मां त्वं रक्षाजित सदा नमस्ते त्वपराजित। विशालाक्षं समारुह्य रक्ष्य मां त्वं रसातले। अकूपार नमस्तुभ्यं महामोह नमोऽस्तु ते। कर्षेशाङ्ग सर्वेषु तथाष्टबाहुपञ्जरम् कृत्वा रक्षस्व मां देव नमस्ते पुरुषोत्तम। एतदुक्तं भगवता वैष्णवं पञ्जरं महत् पुरा रक्षार्थमीशेन कात्यायन्ये द्विजोत्तम। नाशयामास सा यत्र दानवं महिषासुरम् नमरं रक्तबीजं च यथान्यान् सुरकण्टकान्। एतानि ते मयोक्तानि व्रतान्युक्तानि कामिभिः प्रवक्ष्याम्यधुना त्वेतद्वैष्णवं पञ्जरं शुभम्। नमो नमस्ते गोविन्द चक्रं गृह्य सुदर्शकम्। प्राच्यां रक्षस्व मां विष्णो त्वामहं शरणं गतः। गदां कौमोदकीं गृह्य पद्मनाभामि तद्युते यां रक्षस्व मां विष्णो त्वामहं शरणं गतः। हलमादाय सौनन्दं नमस्ते पुरुषोत्तम। प्रतीच्यां रक्ष मे विष्णो भवन्तं शरणं गतः। मुसलं शातनं गृह्य पुण्डरीकाक्ष रक्ष्य माम्। उत्तरस्यां जगन्नाथ भवन्तं शरणं गतः। शारङ्गमादाय च धनुरस्त्रं नारायणं हरे। नमस्ते रक्ष रक्षोघ्न एषान्यां शरणं गतः। पाञ्चजन्यं महाशङ्ख मन्त्रबोध्यं च पङ्कजं प्रगृह्य रक्ष्य मां विष्णो आग्नेय्यां यज्ञसूकरम्।
चरमसूर्यशतं गृह्य खड्गं चन्द्रमसं तथा नैऋत्यां मां च रक्षस्व दिव्यमूर्तेन्द्रकेसरीन् वैजयन्तीं प्रगृह्य त्वं श्रीवत्सं कण्ठभूषणं वायव्यां रक्ष मां देव अश्वत्शीर्ष नमोऽस्तु ते वैनतेयं समारुह्य अन्तरिक्षे जनार्दन मां त्वं रक्षाजित सदा नमस्ते त्वपराजित विशालाक्षं समारुह्य रक्ष मां त्वं रसातले अकूपार नमस्तुभ्यं महामोह नमोऽस्तु ते कर्षेशांग सर्वेषु तथाष्टबाहुपञ्जरं कृत्वा रक्षस्व मां देव नमस्ते पुरुषोत्तम एतदुक्तं भगवता वैष्णवं पञ्जरं महत् पुरा रक्षार्थमीशेन कात्यायन्ये द्विजोत्तम नाशयामास सा यत्र दानवं महिषासुरं नमरं रक्तबीजं च यथान्यान् सुरकण्टकान् एतानि ते मयोक्तानि व्रतान्युक्तानि कामिभिः प्रवक्ष्याम्यधुना त्वेतद्वैष्णवं पञ्जरं शुभं नमो नमस्ते गोविन्द चक्रं गृह्य सुदर्शकं प्राच्यां रक्षस्व मां विष्णो त्वामहं शरणं गतः गदां कौमोदकीं गृह्य पद्मनाभामि तद्युते यां यां रक्षस्व मां विष्णो त्वामहं शरणं गतः हलमादाय सौनन्दं नमस्ते पुरुषोत्तम प्रतीच्यां रक्ष मे विष्णो भवन्तं शरणं गतः मुसलं शातनं गृह्य पुण्डरीकाक्ष रक्ष माम् उत्तरस्यां जगन्नाथ भवन्तं शरणं गतः शारङ्गमादाय च धनुरस्त्रं नारायणं हरे नमस्ते रक्ष रक्षोघ्न ऐशान्यां शरणं गतः पाञ्चजन्यं महाशङ्ख मन्त्रबोध्यं च पङ्कजं प्रगृह्य रक्ष मां विष्णो आग्नेय्यां यज्ञसूकरं चरमसूर्यशतं गृह्य खड्गं चन्द्रमसं तथा नैऋत्यां मां च रक्षस्व दिव्यमूर्तेन्द्रकेसरीन् वैजयन्तीं प्रगृह्य त्वं श्रीवत्सं कण्ठभूषणं वायव्यां रक्ष मां देव अश्वत्शीर्ष नमोऽस्तु ते वैनतेयं समारुह्य अन्तरिक्षे जनार्दन मां त्वं रक्षाजित सदा नमस्ते त्वपराजित विशालाक्षं समारुह्य रक्ष मां त्वं रसातले अकूपार नमस्तुभ्यं महामोह नमोऽस्तु ते कर्षेशांग सर्वेषु तथाष्टबाहुपञ्जरं कृत्वा रक्षस्व मां देव नमस्ते पुरुषोत्तम एतदुक्तं भगवता वैष्णवं पञ्जरं महत् पुरा रक्षार्थमीशेन कात्यायन्ये द्विजोत्तम नाशयामास सा यत्र दानवं महिषासुरं नमरं रक्तबीजं च यथान्यान् सुरकण्टकान् एतानि ते मयोक्तानि व्रतान्युक्तानि कामिभिः प्रवक्ष्याम्यधुना त्वेतद्वैष्णवं पञ्जरं शुभं नमो नमस्ते गोविन्द चक्रं गृह्य सुदर्शकं प्राच्यां रक्षस्व मां विष्णो त्वामहं शरणं गतः गदां कौमोदकीं गृह्य पद्मनाभामि तद्युते यां यां रक्षस्व मां विष्णो त्वामहं शरणं गतः हलमादाय सौनन्दं नमस्ते पुरुषोत्तम प्रतीच्यां रक्ष मे विष्णो भवन्तं शरणं गतः मुसलं शातनं गृह्य पुण्डरीकाक्ष रक्ष माम् उत्तरस्यां जगन्नाथ भवन्तं शरणं गतः शारङ्गमादाय च धनुरस्त्रं नारायणं हरे नमस्ते रक्ष रक्षोघ्न ऐशान्यां शरणं गतः पाञ्चजन्यं महाशङ्ख मन्त्रबोध्यं च पङ्कजं प्रगृह्य रक्ष मां विष्णो आग्नेय्यां यज्ञसूकरं चरमसूर्यशतं गृह्य खड्गं चन्द्रमसं तथा नैऋत्यां मां च रक्षस्व दिव्यमूर्तेन्द्रकेसरीन् वैजयन्तीं प्रगृह्य त्वं श्रीवत्सं कण्ठभूषणं
वायव्यां रक्ष मां देव अश्वशीर्ष नमोऽस्तु ते। वैनतेयं समारुह्य अन्तरिक्षे जनार्दन मां त्वं रक्षाजित सदा नमस्ते त्वपराजित। विशालाक्षं समारुह्य रक्ष मां त्वं रसातले अकूपार नमस्तुभ्यं महामोह नमोऽस्तु ते। कर्षेशांग सर्वेषु तथाष्टबाहुपञ्जरम् कृत्वा रक्षस्व मां देव नमस्ते पुरुषोत्तम। एतदुक्तं भगवता वैष्णवं पञ्जरं महत् पुरा रक्षार्थमीशेन कात्यायन्ये द्विजोत्तम। नाशयामास सा यत्र दानवं महिषासुरं नमरं रक्तबीजं च यथान्यान् सुरकण्टकान्। एतानि ते मयोक्तानि व्रतान्युक्तानि कामिभिः प्रवक्ष्याम्यधुना त्वेतद्वैष्णवं पञ्जरं शुभम्। नमो नमस्ते गोविन्द चक्रं गृह्य सुदर्शकम् प्राच्यां रक्षस्व मां विष्णो त्वामहं शरणं गतः। गदां कौमोदकीं गृह्य पद्मनाभामि तद्युते यां यां रक्षस्व मां विष्णो त्वामहं शरणं गतः। हलमादाय सौनन्दं नमस्ते पुरुषोत्तम प्रतीच्यां रक्ष मे विष्णो भवन्तं शरणं गतः। मुसलं शातनं गृह्य पुण्डरीकाक्ष रक्ष माम् उत्तरस्यां जगन्नाथ भवन्तं शरणं गतः। शारङ्गमादाय च धनुरस्त्रं नारायणं हरे नमस्ते रक्ष रक्षोघ्न ऐशान्यां शरणं गतः। पाञ्चजन्यं महाशङ्ख मन्त्रबोध्यं च पङ्कजं प्रगृह्य रक्ष मां विष्णो आग्नेय्यां यज्ञसूकरम्। चरमसूर्यशतं गृह्य खड्गं चन्द्रमसं तथा नैऋत्यां मां च रक्षस्व दिव्यमूर्तेन्द्रकेसरीन्। वैजयन्तीं प्रगृह्य त्वं श्रीवत्सं कण्ठभूषणं वायव्यां रक्ष मां देव अश्वशीर्ष नमोऽस्तु ते। वैनतेयं समारुह्य अन्तरिक्षे जनार्दन मां त्वं रक्षाजित सदा नमस्ते त्वपराजित। विशालाक्षं समारुह्य रक्ष मां त्वं रसातले अकूपार नमस्तुभ्यं महामोह नमोऽस्तु ते। कर्षेशांग सर्वेषु तथाष्टबाहुपञ्जरम् कृत्वा रक्षस्व मां देव नमस्ते पुरुषोत्तम। एतदुक्तं भगवता वैष्णवं पञ्जरं महत् पुरा रक्षार्थमीशेन कात्यायन्ये द्विजोत्तम। नाशयामास सा यत्र दानवं महिषासुरं नमरं रक्तबीजं च यथान्यान् सुरकण्टकान्। एतानि ते मयोक्तानि व्रतान्युक्तानि कामिभिः प्रवक्ष्याम्यधुना त्वेतद्वैष्णवं पञ्जरं शुभम्। नमो नमस्ते गोविन्द चक्रं गृह्य सुदर्शकम् प्राच्यां रक्षस्व मां विष्णो त्वामहं शरणं गतः। गदां कौमोदकीं गृह्य पद्मनाभामि तद्युते यां यां रक्षस्व मां विष्णो त्वामहं शरणं गतः। हलमादाय सौनन्दं नमस्ते पुरुषोत्तम प्रतीच्यां रक्ष मे विष्णो भवन्तं शरणं गतः। मुसलं शातनं गृह्य पुण्डरीकाक्ष रक्ष माम् उत्तरस्यां जगन्नाथ भवन्तं शरणं गतः। शारङ्गमादाय च धनुरस्त्रं नारायणं हरे नमस्ते रक्ष रक्षोघ्न ऐशान्यां शरणं गतः। पाञ्चजन्यं महाशङ्ख मन्त्रबोध्यं च पङ्कजं प्रगृह्य रक्ष मां विष्णो आग्नेय्यां यज्ञसूकरम्। चरमसूर्यशतं गृह्य खड्गं चन्द्रमसं तथा नैऋत्यां मां च रक्षस्व दिव्यमूर्तेन्द्रकेसरीन्। वैजयन्तीं प्रगृह्य त्वं श्रीवत्सं कण्ठभूषणं वायव्यां रक्ष मां देव अश्वशीर्ष नमोऽस्तु ते। वैनतेयं समारुह्य अन्तरिक्षे जनार्दन मां त्वं रक्षाजित सदा नमस्ते त्वपराजित। विशालाक्षं समारुह्य रक्ष मां त्वं रसातले
अकूपार नमस्तुभ्यं महामोह नमोऽस्तु ते। कर्षेशाङ्ग सर्वेषु तथाष्टबाहुपञ्जरम् कृत्वा रक्षस्व मां देव नमस्ते पुरुषोत्तम। एतदुक्तं भगवता वैष्णवं पञ्जरं महत् पुरा रक्ष्यार्थमीशेन कात्यायन्ये द्विजोत्तमा। नाशयामास सा यत्र दानवं महिषासुरं नमरं रक्तबीजं च यथान्यान् सुरकण्टकान्। एतानि ते मयोक्तानि व्रतान्युक्तानि कामिभिः प्रवक्ष्याम्यधुना त्वेतद्वैष्णवं पञ्जरं शुभम्। नमो नमस्ते गोविन्द चक्रं गृह्य सुदर्शकम्। प्राच्यां रक्षस्व मां विष्णो त्वामहं शरणं गतः। गदां कौमोदकीं गृह्य पद्मनाभामितद्युते यां रक्षस्व मां विष्णो त्वामहं शरणं गतः। हलमादाय सौनन्दं नमस्ते पुरुषोत्तम। प्रतीच्यां रक्ष मे विष्णो भवन्तं शरणं गतः। मुसलं शातनं गृह्य पुण्डरीकाक्ष रक्ष माम्। उत्तरस्यां जगन्नाथ भवन्तं शरणं गतः। शारङ्गमादाय च धनुरस्त्रं नारायणं हरे नमस्ते रक्ष रक्षोघ्न ऐशान्यां शरणं गतः। पाञ्चजन्यं महाशङ्ख मन्त्रबोध्यं च पङ्कजं प्रगृह्य रक्ष मां विष्णो आग्नेय्यां यज्ञसूकरम्। चरमसूर्यशतं गृह्य खड्गं चन्द्रमसं तथा नैऋत्यां मां च रक्षस्व दिव्यमूर्तेन्द्रकेसरीन्। वैजयन्तीं प्रगृह्य त्वं श्रीवत्सं कण्ठभूषणम्। वायव्यां रक्ष मां देव अश्वशीर्ष नमोऽस्तु ते। वैनतेयं समारुह्य अन्तरिक्षे जनार्दन मां त्वं रक्षाजित सदा नमस्ते त्वपराजित। विशालाक्षं समारुह्य रक्ष मां त्वं रसातले अकूपार नमस्तुभ्यं महामोह नमोऽस्तु ते। कर्षेशाङ्ग सर्वेषु तथाष्टबाहुपञ्जरम् कृत्वा रक्षस्व मां देव नमस्ते पुरुषोत्तम। एतदुक्तं भगवता वैष्णवं पञ्जरं महत् पुरा रक्ष्यार्थमीशेन कात्यायन्ये द्विजोत्तमा। नाशयामास सा यत्र दानवं महिषासुरं नमरं रक्तबीजं च यथान्यान् सुरकण्टकान्। एतानि ते मयोक्तानि व्रतान्युक्तानि कामिभिः प्रवक्ष्याम्यधुना त्वेतद्वैष्णवं पञ्जरं शुभम्। नमो नमस्ते गोविन्द चक्रं गृह्य सुदर्शकम्। प्राच्यां रक्षस्व मां विष्णो त्वामहं शरणं गतः। गदां कौमोदकीं गृह्य पद्मनाभामितद्युते यां रक्षस्व मां विष्णो त्वामहं शरणं गतः। हलमादाय सौनन्दं नमस्ते पुरुषोत्तम। प्रतीच्यां रक्ष मे विष्णो भवन्तं शरणं गतः। मुसलं शातनं गृह्य पुण्डरीकाक्ष रक्ष माम्। उत्तरस्यां जगन्नाथ भवन्तं शरणं गतः। शारङ्गमादाय च धनुरस्त्रं नारायणं हरे नमस्ते रक्ष रक्षोघ्न ऐशान्यां शरणं गतः। पाञ्चजन्यं महाशङ्ख मन्त्रबोध्यं च पङ्कजं प्रगृह्य रक्ष मां विष्णो आग्नेय्यां यज्ञसूकरम्। चरमसूर्यशतं गृह्य खड्गं चन्द्रमसं तथा नैऋत्यां मां च रक्षस्व दिव्यमूर्तेन्द्रकेसरीन्। वैजयन्तीं प्रगृह्य त्वं श्रीवत्सं कण्ठभूषणम्। वायव्यां रक्ष मां देव अश्वशीर्ष नमोऽस्तु ते। वैनतेयं समारुह्य अन्तरिक्षे जनार्दन मां त्वं रक्षाजित सदा नमस्ते त्वपराजित। विशालाक्षं समारुह्य रक्ष मां त्वं रसातले अकूपार नमस्तुभ्यं महामोह नमोऽस्तु ते। कर्षेशाङ्ग सर्वेषु तथाष्टबाहुपञ्जरम् कृत्वा रक्षस्व मां देव नमस्ते पुरुषोत्तम। एतदुक्तं भगवता वैष्णवं पञ्जरं महत्
पुरा रक्ष्यार्थमीशेन कात्यायन्ये द्विजोत्तमा नाशयामास सा यत्र दानवं महिषासुरम् नमरं रक्तबीजं च यथान्यान् सुरकण्टकान् एतानि ते मयोक्तानि व्रतान्युक्तानि कामिभिः प्रवक्ष्याम्यधुना त्वेतद्वैष्णवं पञ्जरं शुभम् नमो नमस्ते गोविन्द चक्रं गृह्य सुदर्शकम् प्राच्यां रक्षस्व मां विष्णो त्वामहं शरणं गतः गदां कौमोदकीं गृह्य पद्मनाभामि तद्युते यां रक्षस्व मां विष्णो त्वामहं शरणं गतः हलमादाय सौनन्दं नमस्ते पुरुषोत्तम प्रतीच्यां रक्ष मे विष्णो भवन्तं शरणं गतः मुसलं शातनं गृह्य पुण्डरीकाक्ष रक्ष माम् उत्तरस्यां जगन्नाथ भवन्तं शरणं गतः शारङ्गमादाय च धनुरस्त्रं नारायणं हरे नमस्ते रक्ष रक्षोघ्न ऐशान्यां शरणं गतः पाञ्चजन्यं महाशङ्ख मन्त्रबोध्यं च पङ्कजं प्रगृह्य रक्ष मां विष्णो आग्नेय्यां यज्ञसूकरम् चरमसूर्यशतं गृह्य खड्गं चन्द्रमसं तथा नैऋत्यां मां च रक्षस्व दिव्यमूर्तेन्द्रकेसरीन् वैजयन्तीं प्रगृह्य त्वं श्रीवत्सं कण्ठभूषणं वायव्यां रक्ष मां देव अश्वत्शीर्ष नमोऽस्तु ते वैनतेयं समारुह्य अन्तरिक्षे जनार्दन मां त्वं रक्षाजित सदा नमस्ते त्वपराजित विशालाक्षं समारुह्य रक्ष मां त्वं रसातले अकूपार नमस्तुभ्यं महामोह नमोऽस्तु ते कर्षेशाङ्ग सर्वेषु तथाष्टबाहुपञ्जरं कृत्वा रक्षस्व मां देव नमस्ते पुरुषोत्तम एतदुक्तं भगवता वैष्णवं पञ्जरं महत् पुरा रक्ष्यार्थमीशेन कात्यायन्ये द्विजोत्तमा नाशयामास सा यत्र दानवं महिषासुरम् नमरं रक्तबीजं च यथान्यान् सुरकण्टकान् एतानि ते मयोक्तानि व्रतान्युक्तानि कामिभिः प्रवक्ष्याम्यधुना त्वेतद्वैष्णवं पञ्जरं शुभम् नमो नमस्ते गोविन्द चक्रं गृह्य सुदर्शकम् प्राच्यां रक्षस्व मां विष्णो त्वामहं शरणं गतः गदां कौमोदकीं गृह्य पद्मनाभामि तद्युते यां रक्षस्व मां विष्णो त्वामहं शरणं गतः हलमादाय सौनन्दं नमस्ते पुरुषोत्तम प्रतीच्यां रक्ष मे विष्णो भवन्तं शरणं गतः मुसलं शातनं गृह्य पुण्डरीकाक्ष रक्ष माम् उत्तरस्यां जगन्नाथ भवन्तं शरणं गतः शारङ्गमादाय च धनुरस्त्रं नारायणं हरे नमस्ते रक्ष रक्षोघ्न ऐशान्यां शरणं गतः पाञ्चजन्यं महाशङ्ख मन्त्रबोध्यं च पङ्कजं प्रगृह्य रक्ष मां विष्णो आग्नेय्यां यज्ञसूकरम् चरमसूर्यशतं गृह्य खड्गं चन्द्रमसं तथा नैऋत्यां मां च रक्षस्व दिव्यमूर्तेन्द्रकेसरीन् वैजयन्तीं प्रगृह्य त्वं श्रीवत्सं कण्ठभूषणं वायव्यां रक्ष मां देव अश्वत्शीर्ष नमोऽस्तु ते वैनतेयं समारुह्य अन्तरिक्षे जनार्दन मां त्वं रक्षाजित सदा नमस्ते त्वपराजित विशालाक्षं समारुह्य रक्ष मां त्वं रसातले अकूपार नमस्तुभ्यं महामोह नमोऽस्तु ते कर्षेशाङ्ग सर्वेषु तथाष्टबाहुपञ्जरं कृत्वा रक्षस्व मां देव नमस्ते पुरुषोत्तम एतदुक्तं भगवता वैष्णवं पञ्जरं महत् पुरा रक्ष्यार्थमीशेन कात्यायन्ये द्विजोत्तमा नाशयामास सा यत्र दानवं महिषासुरम् नमरं रक्तबीजं च यथान्यान् सुरकण्टकान् एतानि ते मयोक्तानि व्रतान्युक्तानि कामिभिः
प्रवक्ष्याम्यधुना त्वेतद्वैष्णवं पञ्जरं शुभं। नमो नमस्ते गोविन्द चक्रं गृह्य सुदर्शकं। प्राच्यां रक्षस्व मां विष्णो त्वामहं शरणं गतः। गदां कौमोदकीं गृह्य पद्मनाभामितद्युते। यां यां रक्षस्व मां विष्णो त्वामहं शरणं गतः। हलमादाय सौनन्दं नमस्ते पुरुषोत्तम। प्रतीच्यां रक्ष मे विष्णो भवन्तं शरणं गतः। मुसलं शातनं गृह्य पुण्डरीकाक्ष रक्ष माम्। उत्तरस्यां जगन्नाथ भवन्तं शरणं गतः। शारङ्गमादाय च धनुरस्त्रं नारायणं हरे। नमस्ते रक्ष रक्षोघ्न ऐशान्यां शरणं गतः। पाञ्चजन्यं महाशङ्ख मन्त्रबोध्यं च पङ्कजं। प्रगृह्य रक्ष मां विष्णो आग्नेय्यां यज्ञसूकरं। चरमसूर्यशतं गृह्य खड्गं चन्द्रमसं तथा। नैऋत्यां मां च रक्षस्व दिव्यमूर्ते नृकेसरीन्। वैजयन्तीं प्रगृह्य त्वं श्रीवत्सं कण्ठभूषणम्। वायव्यां रक्ष मां देव अश्वशीर्ष नमोऽस्तु ते। वैनतेयं समारुह्य अन्तरिक्षे जनार्दन। मां त्वं रक्षाजित सदा नमस्ते त्वपराजित। विशालाक्षं समारुह्य रक्ष मां त्वं रसातले। अकूपार नमस्तुभ्यं महामोह नमोऽस्तु ते। कर्षेशाङ्ग सर्वेषु तथाष्टबाहुपञ्जरम्। कृत्वा रक्षस्व मां देव नमस्ते पुरुषोत्तम। एतदुक्तं भगवता वैष्णवं पञ्जरं महत्। पुरा रक्षार्थमीशेन कात्यायन्ये द्विजोत्तम। नाशयामास सा यत्र दानवं महिषासुरं। नमरं रक्तबीजं च यथान्यान् सुरकण्टकान्।